दत्तात्रेयाय नमः। श्री दत्तात्रेय सहस्रनाम स्तोत्रम्। मुनय ऊचु। निखिलागमतत्त्वज्ञ ब्रह्मध्यानपरायण वदास्माकं मुक्त्युपायं सूत सर्वोपकारकम्। सर्वदेवेषु को देव सद्यो मोक्षप्रदो भवेत्। को मनुर्वा भवेत्तस्य सद्य प्रीतिकरो ध्रुवम्। सूत उवाच। निगमागमतत्त्वज्ञो यवधूतश्चिदम्बरः भक्तवात्सल्यप्रवणो दत्त एव हि केवलः। सदा प्रसन्नवदनो भक्तचिन्तैकतत्परः। तस्य नामान्यनन्तानि वर्तन्ते थाप्यदपरम्। दत्तस्य नाम साहस्रं तस्य प्रीतिविवर्धनम्। यस्त्विदं पठते नित्यं दत्तात्रेयमानसः। मुच्यते सर्वपापेभ्यः स सद्यो नात्र संशयः। अन्ते तद्धाम संयाति पुनरावृत्तिदुर्लभम्। अस्य श्रीमद्दत्तात्रेय सहस्रनामस्तोत्रमन्त्रस्य अवधूतऋषिः अनुष्टुपछन्दः दिगम्बरो देवता। ॐ बीजं ह्रीं शक्तिः क्रौं कीलकम्। श्रीदत्तात्रेयप्रीत्यर्थे जपे विनियोगः। ध्यानम् दिगम्बरं भस्मविलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नम्। निर्मानसं श्यामतनुं भजेऽहं दत्तात्रेयं। ब्रह्मसमाधियुक्तम्। स्तोत्रम्। दत्तात्रेयो महायोगी योगेशश्चामरप्रभु। मुनिर्दिगम्बरो बालो मायामुक्तो मदापः। अवधूतो महानाथ शङ्करो मरवल्लभः। महादेवश्चादिदेव पुराण प्रभुरीश्वरः। सत्त्वकृत सत्त्वभृद्भावो सत्त्वात्मा सत्त्वसागरः। सत्त्ववित् सत्त्वसाक्षी च सत्त्वसाध्यो मराधिप। भूतकृद्भृद्भृक्चैव भूतात्मा भूतसम्भवः। भूतभावो भवो भूतवित् तथा भूतकारणः। भूतसाक्षी प्रभूतिश्च भूतानां परमागतिः। भूतसङ्गविहीनात्मा भूतात्मा भूतशङ्करः। भूतनाथो महानाथ आदिनाथो महेश्वरः। सर्वभूतनिवासात्मा भूतसन्तापनाशना। सर्वात्मा सर्वभृत् सर्व सर्वज्ञ सर्वनिर्णयः। सर्वसाक्षी बृहद्भानुः सर्ववित् सर्वमङ्गल। शान्त सत्य समपूर्ण एकाकी कमलापतिः। रामो रामप्रियश्चैव विरामो रामकारणः। शुद्धात्मा पावनोऽनन्त प्रतित परमार्थवृत। हंससाक्षी विभुश्चैव प्रभु प्रलयत्यपि। सिद्धात्मा परमात्मा च सिद्धानां परमागतिः। सिद्धि सिद्धस्तथा साध्य साधनो ह्युत्तमस्तथा। सुलक्षण सुमेधावी विद्यावान् विगतान्तरः। विज्वरश्च महाबाहुर्बहुला नन्दवर्धनः। अव्यक्तपुरुषप्राज्ञ परज्ञ परमार्थदृक्। परापरविनिर्मुक्तो युक्तस्तत्त्वप्रकाशवान्। दयावान् भगवान् भावी भावात्मा भावकारणः। भवसन्तापनाशश्च पुष्पवान् पण्डितो बुधः। प्रत्यक्षवस्तुरविश्वात्मा प्रत्यग्ब्रह्म सनातनः। प्रमाणविगतश्चैव प्रत्याहारनियोजकः। प्रणव प्रणवातीत प्रमुख प्रलयात्मकः। मृत्युञ्जयो विविक्तात्मा शङ्करात्मा परो वपुः। परमस्तनुविज्ञेय परमात्मनि संस्थितः। प्रबोध कलनाधार प्रभाव प्रवरोत्तमः। चिदम्बरश्चिद्विलासश्चिदाकाशश्चिदुत्तमः। चित्तचैतन्यचित्तात्मा देवात्मा परमागतिः। अचेत्यश्चेतनाधारश्चेतना चित्तविक्रमः। चित्तात्मा चेतनारूपो लसत्पङ्कजलोचनः। परं ब्रह्म परं ज्योति परं धाम परं तपः। परं सूत्र परतंत्र पवित्र परमोहवान्। क्षेत्रज्ञ क्षेत्रग क्षेत्र क्षेत्राधार पुरञ्जन। क्षेत्रशून्यो लोकसाक्षी क्षेत्रवान् बहुनायकः। योगेन्द्रो योगपूज्यश्च योग्य आत्मविदां शुचिः। योगमायाधर स्थाणुर अचल कमलापति। योगेशो योगनिर्माता योगज्ञानप्रकाशन। योगपालो लोकपाल संसार तमनाशनः। गुह्यो गुह्यतमो गुप्तो मुक्तो युक्त सनातनः। गहनो गहनाकारो गम्भीरो गणनायकः। गोविन्दो गोपतिर्गोप्ता गोभागो भावसंस्थितः। गोसाक्षी गोतमारिश्च गान्धारो गगनाकृतिः। योगयुक्तो भोगयुक्तः शङ्कामुक्त समाधिमान्। सहज सकलेशान कार्तवीर्य वरप्रद। सरजो विरजापुमान पावन पापनाशन। परावर विनिर्मुक्त परं ज्योति पुरातनः। नानाज्योतिरनेकात्मा स्वयं ज्योति सदाशिव। दिव्यज्योतिर्मयश्चैव सत्यविज्ञानभास्कर। नित्यशुद्ध परपूर्ण प्रकाश प्रकटोद्भवः। प्रमाद विगतश्चैव परेश परविक्रमः। योगी योगो योगपश्च योगाभ्यास प्रकाशनः। योक्ता मुक्ता विधाता च त्राता पाता निरायुधा। नित्यमुक्तो नित्ययुक्त सत्य सत्यपराक्रमः। सत्त्वशुद्धिकर सत्त्वस् तथा सत्त्वभृतां गतिः। श्रीधर श्रीवपु श्रीमान् श्रीनिवासोऽमरार्चितः। श्रीनिधि श्रीपति श्रेष्ठ श्रेयस्करश्चरमाश्रयः। त्यागी त्यागार्थसम्पन्नस्त्यागात्मा त्यागविग्रह। त्यागलक्षण सिद्धात्मा त्यागज्ञस्त्यागकारणः। भोगो भोक्ता तथा भोग्यो भोगसाधनकारणः। भोगी भोगार्थसम्पन्नो भोगज्ञानप्रकाशन। केवल केशव कृष्ण कंवासा कमलालया। कमलासन पूज्यश्च हरिरज्ञानखण्डनः। महात्मा महदादिश्च महेशोत्तमवन्दिता। मनोबुद्धि विहीनात्मा मानात्मा मानवाधिपः। भुवनेशो विभूतिश्च धृतिर्मेधा स्मृतिर्दया। दुःखदावानलो बुद्ध प्रबुद्ध परमेश्वरः। कामः क्रोधः चैव दम्भदर्प मदापः। अज्ञानतिमिरारिश्च भवारी भुवनेश्वर। रूप कृद्रूपभृद्रूपि रूपात्मा रूपकारणः। रूपज्ञो रूपसाक्षी च नामरूपो गुणान्तकः। अमेय प्रमेयश्च प्रमाण प्रणवाश्रयः। प्रमाणरहितो चिन्त्यश्चेतना विगतोज्जर। अक्षरोऽक्षरमुक्तश्च विज्वरो ज्वरनाशनः। विशिष्टो वित्तशास्त्री च दृष्टो दृष्टान्तवर्जिता। गुणेशो गुणकायश्च गुणात्मा गुणभावनः। अनन्तगुणसम्पन्नो गुणगर्भो गुणाधिपः। गणेशो गुणनाथश्च गुणात्मा गणभावनः। गणबन्धुर्विवेकात्मा गुणयुक्त पराक्रमी। अतर्क्य ऋतुरग्निश्च कृतज्ञ सफलाश्रयः। यज्ञश्च यज्ञफलदो यज्ञयुज्यो मरोत्तमः। हिरण्यगर्भ श्रीगर्भ खगर्भ कुणपेश्वरः। मायागर्भो लोकगर्भ स्वयंभूर्भुवनान्तकः। निष्पापो निबिडो नन्दी बोधि बोधसमाश्रयः। बोधात्मा बोधनात्मा च भेदवैतण्डखण्डनः। स्वाभाव्यो भावनिर्मुक्तो व्यक्तो व्यक्तसमाश्रयः। नित्यतृप्तो निराभासो निर्वाण शरणस्रु। गुह्येशो गुणगम्भीरो गुणदोषनिवारणः। गुणसङ्गविहीनश्च योगारेर्दर्पनाशनः। आनन्द परमानन्द स्वानन्द सुखवर्धनः। सत्यानन्द श्चिदानन्द सर्वानन्द परायणः। सद्रूप सहज सत्य स्वानन्द सुमनोहरः। सर्व सर्वान्तरश्चैव पूर्वा पूर्वतरस्तथा। खमय खपर खादि खं ब्रह्मा खतनु खग खवासा खविहीनश्च खनिधि खपराश्रयः। अनन्त आदिरूपश्च सूर्यमण्डलमध्यगः। अमोघ परमामोघ परोक्ष परदः कवि। विश्वचक्षुर्विश्वसाक्षी विश्वबाहुर्धनेश्वरः। धनञ्जयो महातेजास् तेजिष्टस्तेजसः सुखी। ज्योतिर्ज्योतिर्मयो जेता ज्योतिषां ज्योतिरात्मकः। ज्योतिषामपि ज्योतिश्च जनको जनमोहना। जितेन्द्रियो जितक्रोधो जितात्मा जितमानस। जितसङ्गो जितप्राणो जितसंसारवासना। निर्वासनो निरालम्बो निर्योगक्षेमवर्जितः। निरीहो निरहङ्कारो निराशीर्निरुपाधिकः। नित्यबोधो विविक्तात्मा विशुद्धोत्तम गौरव। विद्यार्थी परमार्थी च श्रद्धार्थी साधनात्मकः। प्रत्याहारी निराहारी सर्वहारपरायणः। नित्यशुद्धो निराकाङ्क्षी पारायणपरायणः। अणोरणोतर सूक्ष्मः स्थूल स्थूलतरस्तथा। एकस्तथानेकरूपो विश्वरूप सनातनः। नैकरूपो विरूपात्मा नैकबोधमयस्तथा। नैकनाममयश्चैव नैकविद्याविवर्धनः। एक एकान्तिकश्चैव नानाभावविवर्जितः। एकाक्षरस्तथा बीज पूर्णबिम्ब सनातनः। मन्त्रवीर्यो मन्त्रबीज शास्त्रवीर्यो जगत्पतिः। नानावीर्य धरश्चैव शक्रेश पृथिवीपतिः। प्राणेश प्राणदप्राण प्राणायामपरायणः। प्राणपञ्चकनिर्मुक्तः। कोशपञ्चकवर्जिता। निश्चलो निष्कलो सङ्गो निष्प्रपञ्चो निरामयः। निराधारो निराकारो निर्विकारो निरञ्जनः। निष्प्रतीतो निराभासो निरासक्तो निराकुलः। निष्ठा सर्वगतश्चैव निरारम्भो निराश्रयः। निरन्तर सर्वगुप्ता शान्तो दान्तो महामुनिः। निःशब्द सुकृत स्वस्थ सत्यवादी सुरेश्वरः। ज्ञानदो ज्ञानविज्ञानी ज्ञानात्मा नन्दपूरितः। ज्ञानयज्ञ विदां दक्षो ज्ञानाग्निर्ज्वलनो बुधः। दयावान् भवरोगारेश चिकित्सा चरमागतिः। चन्द्रमण्डलमध्यस्थश्चन्द्रकोटिसुशीतलः। यन्त्रकृत् परमो यन्त्री यन्त्रारूढपराजितः। यन्त्रविद्यन्त्रवासाश्च यन्त्राधारोधराधर। तत्त्वज्ञस्तत्त्वभूतात्मा महत्तत्त्वप्रकाशनः। तत्त्वसङ्ख्यानयोगज्ञ साङ्ख्यशास्त्रप्रवर्तकः। अनन्तविक्रमो देवो माधवश्च धनेश्वरः। साधु साधुवरिष्ठात्मा सावधानो मरोत्तमः। निस्सङ्कल्पश्च निराधारो दुर्धरो ह्यात्मवित्पतिः। आरोग्य सुखदश्चैव प्रवरो वासवस्तथा। परेश परमोदार प्रत्यक्चैतन्यदुर्गमः। दुराधर्षो दुरावासो दुरत्व परिनाशनः। वेदविद्वेदकृद्वेदो वेदात्मा विमलाशयः। विविक्तसेवी संसार श्रमनाशनकस्तथा। ब्रह्मयोनिर्बृहद्योनिर्विश्वयोनिर्विदेहवान्। विशालाक्षो विश्वनाथो हाटकाङ्गदभूषणः। अबाध्यो जगदाराध्यो जगदारजवपालनः। जनवान् धनवान् धर्मी धर्मगो धर्मवर्धनः। अमृत शाश्वत साध्य सिद्धिद सुमनोहरः। खलु ब्रह्म खलु स्थानो मुनीनां परमागतिः। उपद्रष्टा तथा श्रेष्ठ शुचिर्भूतो ह्यनामयः। वेदसिद्धान्तवेद्यश्च मानसाह्लादवर्धनः। देहादन्यो गुणादन्यो लोकादन्यो विवेकवी। दुष्टस्वप्न हरश्चैव गुरुर्वरोत्तमः। कर्मी कर्म विनिर्मुक्तः सन्न्यासी साधकेश्वरः। सर्वभावविहीनश्च तृष्णासङ्गनिवारकः। त्यागी त्यागवपुस्त्याग त्यागदानविवर्जितः। त्यागकारण त्यागात्मा सद्गुरु सुखदायकः। दक्षो दक्षादिवन्द्यश्च ज्ञानवादप्रवर्तकः। शब्दब्रह्ममयात्मा च शब्दब्रह्म प्रकाशवान्। ग्रसिष्णु प्रभविष्णुश्च सहिष्णुर्विगतान्तरः। विद्वत्तमो महावन्द्यो विशालोत्तमवाङ्मुनिः। ब्रह्मविद ब्रह्मभावश्च ब्रह्मर्षिर्ब्राह्मणप्रियः। ब्रह्म ब्रह्मप्रकाशात्मा ब्रह्मविद्या प्रकाशनः। अत्रिवंश प्रभूतात्मा तापसोत्तमा वन्दिता। आत्मवासी विधेयात्मा यत्रिवंश विवर्धना। प्रवर्तनो निवृत्तात्मा प्रलयोदकसन्निभः। नारायणो महागर्भो भार्गव प्रियकृत्तमः। सङ्कल्पदुःखदलनः संसारतमनाशनः। त्रिविक्रम श्रीधारकास्त्री मूर्तिस्त्रिगुणात्मक। भेदत्रय हरश्चैव तापत्रय निवारकः। दोषत्रय विभेदी च संशयार्णवखण्डना। असंशयस्त्वसम्मूढो यवादी राजवन्दितः। राजयोगी महायोगी स्वभाव गलितस्तथा। पुण्यश्लोको पवित्राङ्घिर्ध्यानयोगपरायणः। ध्यानस्थो ध्यानगम्यश्च विधेयात्मा पुरातनः। अविज्ञेयो ह्यन्तरात्मा मुख्यबिम्ब सनातनः। जीवसञ्जीवनो जीवश्चिद्विलासश्चिदाश्रयः। महेन्द्रोऽमरमन्यश्च योगेन्द्रो योगवित्तमः। योगधर्मास्तथा योगस्तत्त्वस्तत्त्वविनिश्चयः। नैकबाहुरनन्तात्मा नैकनाम पराक्रमः। नैकाक्षी नैकपादश्च नाथनाथोत्तमोत्तमः। सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रपात्। सहस्ररूपदृक्चैव सहस्रार्मयोद्भवः। त्रिपादपुरुषश्चैव त्रिपादूर्ध्वस्तथैव च। त्र्यम्बकश्च महावीर्यो योगवीर्यविशारदः। विजयी विनयी जेता वीतरागी विराजितः। रुद्रो रौद्रो महाभीम प्राज्ञमुख्य सदा शुचि। अन्तर्ज्योतिरनन्तात्मा प्रत्यगात्मा निरन्तरः। अरूप आत्मरूपश्च सर्वभाव विनिर्वृतः। अन्तशून्यो बहिःशून्यः शून्यात्मा शून्यभावनः। अन्तपूर्णो बहिःपूर्णः पूर्णात्मा पूर्णभावनः। अन्तस्त्यागी बहिस्त्यागी त्यागात्मा सर्वयोगवान्। अन्तर्योगी बहिर्योगी सर्वयोगपरायणः। अन्तर्भोगी बहिर्भोगी सर्वभोगविदुत्तमः। अन्तर्निष्ठो बहिर्निष्ठः सर्वनिष्ठामयस्तथा। बाह्यान्तरविमुक्तश्च बाह्यान्तरविवर्जितः। शान्त शुद्धो विशुद्धश्च निर्वाण प्रकृते पर। अकाल कालनेमी च कालकालो जनेश्वरः। कालात्मा कालकर्ता च कालज्ञ कालनाशनः। कैवल्यपददाता च कैवल्य सुखदायकः। कैवल्यकलनाधारो निर्भरो हर्षवर्धनः। हृदयस्थो ऋषिकेशो गोविन्दो गर्भवर्जितः। सकलागमपूज्यश्च निगमो निगमाश्रयः। पराशक्ति पराकीर्ति परावृत्तिर्निधिस्मृतिः। परविद्या पराक्षान्तिर्विभक्तिर्युक्तसद्गतिः। स्वप्रकाश प्रकाशात्मा परसंवेदनात्मकः। स्वसेव्य स्वविदां स्वात्मा स्वसंवेद्यो न गक्षमि। स्वानुसन्धानशीलात्मा स्वानुसन्धानगोचरा। स्वानुसन्धानशून्यात्मा स्वानुसन्धानकाश्रयः। स्वबोधदर्पणो भङ्ग कन्दर्प कुलनाशनः। ब्रह्मचारी ब्रह्मवेत्ता ब्राह्मणो ब्रह्मवित्तमः। तत्त्वबोध सुधावर्ष पावन पापपावकः। ब्रह्मसूत्र विधेयात्मा ब्रह्मसूत्रार्थनिर्णयः। आत्यन्तिको महाकल्प संकल्पावर्तनाशनः। आधिव्याधिहरश्चैव संशयार्णवशोषकः। तत्त्वात्मज्ञानसन्देशो महानुभवभाविता। आत्मानुभवसम्पन्न स्वानुभाव सुखाश्रयः। अचिन्त्यश्च बृहद्भानु प्रमादोत्कर्षनाशनः। अनिकेत प्रशान्तात्मा शून्यवासो जगद्वपुः। चिद्गतिश्चिन्मयश्चक्री मायाचक्र प्रवर्तकः। सर्ववर्णविदारम्भी सर्वारम्भ परायणः। पुराण प्रवरो दाता सुन्दर कनकाङ्गदी। अनुसूयात्मजो दत्त सर्वज्ञ सर्वकामदः। कामजीत कामपालश्च कामी कामप्रदागमः। कामवान् कामपोषश्च सर्वकामनिवर्तकः। सर्वकर्म फलोत्पत्ति सर्वकामफलप्रदः। सर्वकर्मफलैः पूज्य सर्वकर्मफलाश्रयः। विश्वकर्मा कृतात्मा च कृतज्ञ सर्वसाक्षिकः। सर्वारम्भ परित्यागी जडोन्मत्त पिशाचवान्। भिक्षुर्भेक्षाकरश्चैव भिक्षाहारी निराश्रमी। अकुलश्चानुकूलश्च विकलो यकलस्तथा। जटिलो वनचारी च दण्डी मुण्डी च गण्डवान्। देहधर्मविहीनात्मा हेकाकी सङ्गवर्जितः। आश्रम्यनाश्रमारम्भो नाचारि कर्मवर्जितः। असन्देही च सन्देहिन किञ्चिन्न च किञ्चन। नृदेही देहशून्यश्च नाभावी भावनिर्गतः। ना ब्रह्मा च परब्रह्मा स्वयमेव निराकुलः। अनघश्चा गुरुश्चैव नाथनाथो तमो गुरु। द्विभुज प्राकृतश्चैव जनकश्च पितामहः। अनात्मा न च नानात्मा नीतिर्नीतिमतां वर। सहज सदृशसिद्ध एकश्चिन्मात्र एव च। न कर्तापि च कर्ता च भोक्ता भोगविवर्जितः। तुरीयस्तुरीयातीत स्वच्छ सर्वमयस्तथा। सर्वाधिष्ठानरूपश्च सर्वधेयविवर्जितः। सर्वलोकनिवासात्मा सकलोत्तमवन्दितः। देहभृद्देहकृच्चैव देहात्मा देहभावनः। देही देहविभक्तश्च देहभावप्रकाशनः। लयस्थो लयविच्चैव लयाभावश्च बोधवान्। लयातीतो लयशान्तो लयभावनिवारणः। विमुख प्रमुखश्चैव प्रत्यङ्मुखवदाचरी। विश्वभुक् विश्वदृक् विश्वो विश्वक्षेमकरस्तथा। अविक्षिप्तो प्रमादी च पररद्धि परमार्थदृक्। स्वानुभावविहीनश्च स्वानुभावप्रकाशना। निरिन्द्रियश्च निरबुद्धिर्निराभासो निराकृतः। निरहङ्कारो रूपात्मा निर्वपु सकलाश्रयः। शोकदुःखहरश्चैव भोगमोक्षफलप्रद। सुप्रसन्नस्तथा सूक्ष्म शब्दब्रह्मार्थसङ्ग्रह। आगमापायशून्यश्च स्थानदश्च सतां गतिः। अकृत सुकृतश्चैव कृतकर्म विनिर्वृतः। भेदत्रयहरश्चैव देहत्रय विनिर्गतः। सर्वकाममयश्चैव सर्वकामनिवर्तकः। सिद्धेश्वरोजर पञ्चबाणदर्पहुताशनः। चतुरक्षरबीजात्मा स्वभुश्चित्कीर्तिभूषणः। अगाधबुद्धिरक्षुब्धश्चन्द्रसूर्याग्निलोचनः। यमद्रष्टोऽतिसंहर्ता परमानन्दसागरः। लीला विश्वम्भरो भानुर्भैरवो भीमलोचनः। ब्रह्मचरमाम्बरकालस्त्वचलश्चलनान्तकः। आदिदेवो जगद्यो निर्वासवारी विमर्दनः। विकर्म कर्ममरकर्मज्ञो न्यन्यगमको गमा। अबद्धकर्मा शून्यश्च कामरागकुलक्षयः। योगान्धकारमथना पद्मजन्मादिवन्दितः। भक्तकामोऽग्रजश्चक्री भावनिर्भावभावक। वेदान्तको महानग्र्यो निगुहो गोचरान्तकः। कालाग्निशमनः शङ्खचक्रपद्म गदाधरः। दीप्तो दीनपतिशास्ता स्वच्छन्दो मुक्तिदायकः। व्योमधर्माम्बरो भेत्ता भस्मधारी धराधरः। धर्मगुप्तोऽन्वयात्मा च व्यतिरेकार्थनिर्णयः। एकोऽनेकगुणाभासा भासनिर्भासवर्जितः। भावा भाव स्वभावात्मा भावा भाव विभाववे। योगी हृदय विश्रामो अनन्तविद्या विवर्धनः। विघ्नान्तकस्त्रिकालज्ञस्तत्त्वात्मा ज्ञानसागरः। तत्त्वात्मा ज्ञानसागरः। तत्त्वात्मा ज्ञानसागरः। फलश्रुतिः। इदेदं दत्तसाहस्रं सायं प्रातः पठेत्तु यः। स इहामुत्र लभते निर्वाणं परमं सुखम्। गुरुवारे दत्तभक्तो भक्तिभावसमन्विता। पठेत सदैव यो हेत स लभेत् चिन्तितं ध्रुवम्। इति श्रीमद् दत्तात्रेयपुराणोक्तं श्रीदत्तात्रेयसहस्रनामस्तोत्रं सम्पूर्णम्। ॐ श्री दत्तात्रेय चरणार्पणमस्तु। ॐ श्री अवधूतचिन्तन श्री गुरुदेव दत्त। श्री अवधूतचिन्तन श्री गुरुदेव दत्त। श्री अवधूतचिन्तन श्री गुरुदेव दत्त। दिगंबरा दिगंबरा श्रीपादवल्लभ दिगंबरा। दिगंबरा दिगंबरा श्रीपादवल्लभ दिगंबरा। दिगंबरा दिगंबरा श्रीपादवल्लभ दिगंबरा। ॐ श्री दत्तनारायण भगवान्।